चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष मां चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष माम् रत्नसानुशरासनं रजताद्रिशृङ्गनिकेतनं सिञ्जनीकृतपन्नगेश्वर मच्युतानलसायकं क्षिप्रदग्धपुरत्रयं त्रिदिवालयैरभिवन्दितं चन्द्रशेखरमाशये मम किं करिष्यति वै यमः पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितं फाललोचनजातपावकदग्धमन्मथविग्रहं भस्मदिग्धकळेबरं भवनाशनं भवमव्ययं चन्द्रशेखर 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 रक्ष माम् मत्तवारणमुख्यचर्मकृतोत्तरीयमनोहरं पङ्कजासन पद्मलोचन पूजिताङ्घ्रिसरोवरं देवसिन्धुतरङ्गसीकरसिक्तशुभ्रजटाधरं चन्द्रशेखर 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 पाहि माम् यक्षराजसखं पथाक्षहरं भुजङ्गविभूषणं शैलराजसुतापरिष्कृतचारुवामकळेबरं क्ष्वेलनीलगलं परश्वधधारिणं मृगधारिणं चन्द्रशेखर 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 पाहि माम् कुण्डलीकृतकुण्डलेश्वरकुण्डलं वृषवाहनं नारदादिमुनीश्वरस्तुत वैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकं चन्द्रशेखर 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 रक्ष माम् भेषजं भवरोगिणामखिलापदामपहारिणं दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनं भक्तिमुक्तिफलप्रदं सकलाघसङ्घनिवर्हणं चन्द्रशेखर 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 रक्ष माम् भक्तवत्सलमर्चितं निधिमक्षयं हरितम्बरं सर्वभूतपतिं परात्परमप्रमेयमनुत्तमं सोमवारणभूहुताशन सोमपानिखिलाकृतिं चन्द्रशेखर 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 पाहि माम् विश्वसृष्टिविधायिनं पुनरेव पालनतत्परं संहरन्तमपि प्रपञ्चमशेषलोकनिवासिनं क्रीडयन्तमहर्निशं गणनाथयूधसमन्वितं चन्द्रशेखर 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 रक्ष माम् मृत्युभीतिमृकण्डुसूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पठेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुररोगतमखिलार्थसम्पदमादरं पूर्णमायुररोगतमखिलार्थसम्पदमादरं चन्द्रशेखर एव तस्य ददाति मुक्तिमयत्नतः
चन्द्रशेखर एव तस्य ददाति मुक्तिमयत्नतः चन्द्रशेखर एव तस्य ददाति मुक्तिमयत्नतः మనం కర్ణాటకలోని కోటిలింగేశ్వర స్వామి గుడిలో ఉన్నాము. ఇక్కడ ఈ టెంపుల్ మహా అద్భుతంగా ఉంది. ఈ శివలింగాలు ఇవన్నీ చూడడానికి 2 కళ్ళకు వచ్చాము. మహా అద్భుతమైన క్షేత్రానికి వచ్చినాము. ఈరోజు కార్తీక మాసం కావడంతో ఈరోజు మనం చూడడం నిజంగా మా పూర్వజన్మ సుకృతం. ఇంతటి మహా అద్భుతమైన క్షేత్రాన్ని సందర్శించడం మా పూర్వజన్మ సుకృతం మేము భావిస్తున్నాము. কোন অ্যাড্রেস বন্ধ করে দেবে পড়া সেন্টার